श्रीमद्वाल्मीकिरामायणे युद्धकाण्डः प्रथमः सर्गः। हनुमत्प्रशंसनम्। श्रुत्वा हनुमतो वाक्यं यथा वदभिभाषितं रामः प्रीतिसमायुक्तो वाक्यमुत्तरमब्रवीत्। कृतं हनुमता कार्यं सुमहद्भुवि दुष्करं मनसापि यदन्येन न शक्यं धरणीतले। न हि त्वं परिपश्यामि यस्तरेत महोदधिम् अन्यत्र गरुडाद्वायोरन्यत्र च हनुमतः। देवदानवयक्षाणां गन्धर्वोरगरक्षसाम् अप्रधृष्यां पुरीं लङ्कां रावणेन सुरक्षितां। यो वीर्यबलसम्पन्नो द्विषद्भिरनिवारितः प्रविष्टः सत्त्वमाश्रित्य श्वसन् को नाम निष्क्रमेत्। को विषेत् सुदुराधर्षां राक्षसैश्च सुरक्षितां। यो वीर्यबलसम्पन्नो न समः स्यात् हनुमतः। भृत्यकार्यं हनुमता सुग्रीवस्य कृतं महत् एवं विधाय स्वबलं सदृशं विक्रमस्य च। यो हि भृत्यो नियुक्तः सन् भर्त्रा कर्मणि दुष्करे कुर्यात् तदनुरागेण तमाहुः पुरुषोत्तमं। भृत्यस्तो यः परं कार्यं न कुर्यान्नृपतेः प्रियं भृत्यो युक्तः समर्थश्च तमाहुर्मध्यमं नरम्। नियुक्तो नृपतेः कार्यं न कुर्याद्यः समाहितः भृत्यो युक्तः समर्थश्च तमाहुः पुरुषाधमं। तन्नियोगे नियुक्तेन कृतं तृत्यं हनुमता न चात्मा लघुतां नीतः सुग्रीवश्चापि तोषितः। अहञ्च रघुवंशश्च लक्ष्मणश्च महाबलः वैदेह्यादर्शने वाद्या धर्मतः परिरक्षिताः। इदं तु मम दीनस्य मनोभूयः प्रकर्षति यदि हास्य प्रियाख्यातुर्न कुर्मि सदृशं प्रियं। येष सर्वस्वभूतस्थो परिष्वङ्गो हनुमतः मया कालमिमं प्राप्य दत्तश्चास्तु महात्मनः। इत्युक्त्या प्रीतिरिष्टाङ्गो रामस्तं परिषस्वजे हनुमन्तं महात्मानं कृतकार्यमुपागतं। ध्यात्वा पुनरुवाचेदं वचनं रघुसत्तमः हरीणामीश्वरस्यैव सुग्रीवस्योपशृण्वतः। सर्वथा सुकृतं तावत् सीतायाः परिमार्गणं सागरं तु समासाद्य भूयो नष्टं मनो मम। कथन्नाम समुद्रस्य दुष्पारस्य महाम्भसः हरयो दक्षिणं पारं गमिष्यन्ति समाहिताः। यद्यप्येष दुर्वृत्तान्तो वैदेह्यागदितो मम समुद्रपारगमने हरीणां किमिवोत्तरम्। इत्युक्त्वा शोकसम्भ्रान्तो रामः शत्रुनिवर्रणः हनुमन्तं महाबाहुस्ततोऽध्यानमुपागमत्। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां युद्धकाण्डे हनुमत्प्रशंसनं नाम प्रथमः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।